ॐ गणनां त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद नः शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। अधात पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवः स्वः। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषः शिवतमा शिवं बभूवते धनुः शिवासरव्याय तव दयानो रुद्रमृडया। ॐ नमो भगवते रुद्राय। पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवः स्वः। ॐ मं निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गग्स्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवः स्वः। ॐ शिं अपयितु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु। पर्णं वनस्पतेरिवाविनस्सी यतागुं दशिष्यशतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। शिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवः स्वः। ॐ वां प्राणानां ग्रन्थिरशिरुद्रोमा विशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवः स्वः। ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवः स्वः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पद्दितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरघं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं सूरिणः। ॐ नमो भगवते रुद्राय। नम ॐ पूर्वमुखाय नमः। ॐ भूर्भुवः स्वः। ॐ मं अघोरेभ्योऽधघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः।
कालाबभ्रवराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्घीर्णदंश्राङ्कुरं सर्पप्रोतकपालसुक्तिसकलव्याकीर्णसच्चेकरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखं ॐ नमो भगवते रुद्राय मम ॐ दक्षिणमुखाय नमः ॐ भूर्भुवस्सुवः ॐ शिं सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेणप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्राधिमरुध्यनैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो नोन्मनाय नमः गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणसंसक्तकरुणोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वाम ॐ उत्तरामुखाय नमः ॐ भूर्भुवस्सुवः ॐ यं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायुव्यान्नीललोहितः ऊर्ध्वेति लोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेतो न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिषाकशीः या शिखायै नमः अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषाघुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रसो ये रुद्रा अधिभूम्यां तेषाघुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः अगुंसत्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिर्धुरो न सतो नुसद्वरसदृशसब्जोमसदब्जागोजारुतजा अद्रिजारुतं बृहतो भ्रुवोर्मध्याय नमः त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु नेत्राभ्यां नमः नमस्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षशतेषुधे निशीर्यशिल्याणां मुखा शिवो नः सुमना भवा मुखाय नमः नीलग्रीवास्थितिकण्ठाः सर्वा अधः क्षमाचराः
तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवास्थितिकण्ठादिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दुष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मेडिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्दृणक्तु परित्वेषस्य धुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मणिबन्धाभ्यां नमः ये तीर्धानि प्रचरन्तु शुकावन्तो निशङ्किनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तज्जनेभ्यः नमः अघोरेभ्यो दघोरेभ्यो घोरगुरुतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यः नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्किरिखेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विद्युं धनुक्कपर्धिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आबुरस्य निसङ्गतिः जठराय नमः हिरण्यगर्भसमवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः मीडिष्ठमसि वतमसि वौनः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचिरपिनाकं बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विसिकासक्तवर्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्येषु विबध्यन्ति पात्रेषु विपतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सचिराजातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवः सुवरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेप्यतरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः ऊर्भ्यां नमः येष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवततधन्वा पिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगुं सृष्टसि सोमपा बाहुषद्यो ऊर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीयारदेन रक्षोहा मित्रागुम् अपबाधमानः जङ्गाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्फाभ्यां नमः ये पथां पतिरक्षय ऐलवृदा युयुतः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः
तृतीयनेत्राय नमः प्रमुञ्च धन्वनस्त्वमुपयोरात्मयोर्ज्यां याश्च ते हस्तैषवपराता भगवो वपाम् अस्त्राय पटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः। ओं नमो भगवते रुद्रायै नमस्काराण्यसेतु। ॐ मूर्ध्न्यै नमः। ॐ नासिकायै नमः। ॐ मूर्ध्न्यै नमः। नं नासिकायै नमः। ॐ ललाटाय नमः। भं मुखाय नमः। गं कण्ठाय नमः। वर्महृदयाय नमः। तें दक्षिणहस्ताय नमः। रुं वामहस्ताय नमः। द्रां नाभ्ये नमः। यं पादाभ्या नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। पादाभ्या नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। ऊरुभ्या नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। हृदयाय नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। मुखाय नमः। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। मूर्ध्न्यै नमः। ॐ अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः। हंसाम् अंगुष्ठाभ्या नमः। हंसीं तर्जनीभ्या नमः। हंसो मध्यमाभ्या नमः। हंसैम् अनामिकाभ्या नमः। हंसौं कनिष्ठिकाभ्या नमः। हंसः करतलकर्पृष्ठाभ्या नमः। हंसां हृदयाय नमः। हंसीं शिरसे स्वाहा। हंसों शिखायै वषटों हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटों हंसः अस्त्राय पटों। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः। गमागमस्थं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं। देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञनिर्माल्यं सोऽहं भावेन पूजयेतु। हंस हंस परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत्। ॐ भूर्भुवः स्वः। ॐ त्रातारमिन्द्रपवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् हुवेणुचक्रं पुरुहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः। ॐ नमो भगवते रुद्राय। ॐ पूर्वदिग्भागे इन्द्राय नमः। ॐ भूर्भुवः स्वः। ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाचिश्रेष्ठाः यजिष्ठो वह्नितमस्सोऽसु चानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो। ॐ नमो भगवते रुद्राय। नम ॐ आग्नेयदिग्भागे अग्नये नमः। ॐ भूर्भुवः स्वः। ॐ सुगन्धपन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामा। ॐ नमो भगवते रुद्राय। ॐ दक्षिणदिग्भागे यमाय नमः। ॐ भूर्भुवः स्वः। ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्छसातयित्या नमो देवि निवृते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय। भं ॐ निवृतदिग्भागे निवृतये नमः। ॐ भूर्भुवः स्वः। ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः
अहेडमानो वरुणेह बोदृसगुं समान आयुप्रमोषीः। ॐ नमो भगवते रुद्राय। घं ॐ पश्चिमदिग्भागे वरुणाय नमः। ॐ भूर्भुवः सुवः। ॐ वं आनो नियुध्यस्तनेभिरध्वरं सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तिभिः सदा नः। ॐ नमो भगवते रुद्राय। वं ॐ वायवदिग्भागे वायवे नमः। ॐ भूर्भुवः सुवः। ॐ ते वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नीं। ॐ नमो भगवते रुद्राय। तें ॐ उत्तरदिग्भागे कुबेराय नमः। ॐ भूर्भुवः सुवः। ॐ रुं तमीश आनञ्जगतस्तस्तु षष्पतिं धियञ्जिन्वमवसे होमये वयं पूषाणो यदा वेदसामसद्वृधे रक्षिता पायुरदब्धस्वस्तये। ॐ नमो भगवते रुद्राय। रुं ॐ ईशान्यदिग्भागे ईशानाय नमः। ॐ भूर्भुवः सुवः। ॐ द्रां अस्मे रुद्रामेहना पर्वतासो पुत्रहत्यै बलहूतौषजोषाः यः संसते स्तवते धायि वज्रयन्द्रस्येष्ट अस्मा पवन्तु देवाः। ॐ नमो भगवते रुद्राय। ध्रां ॐ ऊर्ध्वदिग्भागे आकाशाय नमः। ॐ भूर्भुवः सुवः। ॐ यं स्योना पृथिवीभवानृक्षरा निवेशनीं यच्चानः ॐ नमो भगवते रुद्राय। यं ॐ अधोदिग्भागे पृथिव्यै नमः। ॐ भूर्भुवः सुवः। ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् उवेनुचक्रं पुरुहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय। ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः। ॐ भूर्भुवः सुवः। ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाचि चेष्टाः यजिष्ठो वर्णितमस्सो सुषाणो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय। ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः। ॐ भूर्भुवः सुवः। ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। सुगन्धः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय। ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः। ॐ भूर्भुवः सुवः। ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरुते तुभ्यमस्तु। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय। भं ॐ निरृतदिग्भागे मुखस्थाने निरृतये नमः। ॐ भूर्भुवः सुवः। ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोदृसगुं समान आयुप्रमोषीः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च।
ఓం నమో భగవతే రుద్రాయ గం ఓం పశ్చిమదిగ్భాగే బాహుస్థానే వరుణాయ నమః ఓం భూర్భువస్సువః ఓం వం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఆనో నియుద్భ్యస్యతి నేభిరద్భరం సహస్రణీవిరుపయాహి యజ్ఞం వాయో అస్మిన్ హవిషి మాదయస్వ యోయం పాత స్వస్తిభిः సదా నః నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ వం ఓం వాయవదిగ్భాగే నాసికాస్థానే వాయవే నమః ఓం భూర్భువస్సువః ఓం తే నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ వయగుం సోమవ్రతే తవ మనస్తనోషు బిభ్రతః ప్రజావంతో అశీమహి ఇంద్రాణీ దేవీ సుభగా సుపత్నీ నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ తేం ఓం ఉత్తరదిగ్భాగే జఠరస్థానే కుబేరాయ నమః ఓం భూర్భువస్సువః ఓం రుం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ తమీశ ఆనంజగతస్తస్తు షష్పతిం ధియం జన్మమవసే హోమయే వయం పూషాణో యదా వేద సామసద్రుధే రక్షితా పౌరుదబ్ధస్వస్తయే నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ రుం ఓం ఈశాన్యదిగ్భాగే నాభిస్థానే ఈశానాయ నమః ఓం భూర్భువస్సువః ఓం ద్రాం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ అస్మే రుద్రామేహనా పర్వతాసో వృత్తహత్ర్యే బరహూతౌ షజోషాః యస్యంసతే స్తవతే ధాయి వజ్రయింద్రజ్యేష్ఠా అస్మాం అవంతు దేవాః నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ ద్రాం ఓం ఊర్ధ్వదిగ్భాగే మూర్ధస్థానే ఆకాశాయ నమః ఓం భూర్భువస్సువః ఓం యం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ శోనా పృథివీ భవాన్ వృక్షరాణి వేశనీం యచ్చానశర్మ సప్రదాః నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ ఓం నమో భగవతే రుద్రాయ యం ఓం అధోదిగ్భాగే పాదయోస్థానే పృథివ్యై నమః ఓం భూర్భువస్సువః ఓం అం విభూరసి ప్రవాహనో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మామాహి గుంసీః ఓం నమో భగవతే రుద్రాయ అం ఓం భూర్భువస్సువరోం శిఖాస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఆం వన్హిరసి హవ్యవాహనో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఆం ఓం భూర్భువస్సువరోం శిరసి స్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఇం స్వాత్రోషి ప్రచేతా రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఇం ఓం భూర్భువస్సువరోం మూర్ధ్నిస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఈం తుదోసి విశ్వవేదా రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రుహి మామాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఈం ఓం భూర్భువస్సువరోం లలాటస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఉం ఉసిగసి కవిరౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఉం ఓం భూర్భువస్సువరోం నేత్రయోస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఊం అంగాలిరసి బంబారి రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః
ఓం నమో భగవతే రుద్రాయ. ఓం ఓం భూర్భువస్సువరోం కర్ణయోస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం రుం అవస్యురసిదువస్వా రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. రుం ఓం భూర్భువస్సువరోం ముఖస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం రూం సంధ్యూరసిమార్జాలీయో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. రూం ఓం భూర్భువస్సువరోం కంఠస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం రుం సమ్రాడసుకృశానో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. రుం ఓం భూర్భువస్సువరోం బాహువోస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం రూం పరిషద్ధ్యోచిపవమానో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. రూం ఓం భూర్భువస్సువరోం హృదయస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం ఏం ప్రతక్వాసి నమస్వా రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. ఏం ఓం భూర్భువస్సువరోం నాభిస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం ఐం అసమృష్టోసి హవ్యసూదో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. ఐం ఓం భూర్భువస్సువరోం కటిస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం ఓం ఋతధామాసి సువర్జ్యోతి రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. ఓం ఓం భూర్భువస్సువరోం ఊరుస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం ఔం బ్రహ్మజ్యోతిరసిసువర్ధామా రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. ఔం ఓం భూర్భువస్సువరోం జానుస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం అం అజోస్యేకపాత్రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. అం ఓం భూర్భువస్సువరోం జంగాస్థానే రుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం అహం అహిరసి బుధ్నయో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రిహి మామాహి గుంసీః. ఓం నమో భగవతే రుద్రాయ. అహవోం భూర్భువస్సువరోం పాదయోస్థానే రుద్రాయ నమః. త్వగస్త్రిగతైః సర్వపాపైః ప్రముచ్యతే సర్వభూతేష్వపరాజితో భవతి. తతో భూతప్రేతపిశాచబద్ధబ్రహ్మరాక్షసయక్షయమదూతశాకినీ డాకినీ అగ్నిసర్పస్వాపదం శత్రుతస్కరజ్వరాద్యోపద్యోపదం శత్రుతస్కరజ్వరాద్యుపద్రవజోపఘాతా సర్వే జ్వలంతం పశ్యంతు మాం రక్షन्तు యజమానం రక్షन्तు సర్వాన్ మహాజనాన్ రక్షन्तు సకుటుంబానాం రక్షन्तు. ఓం మనోజ్యోతిర్జషదామాజ్యం విచ్ఛిన్నై యజ్ఞగుం సమిమం దదాతు. బృహస్పతిస్తనుతానుతం బృహస్పతిస్తనుతామిమన్నో విశ్వే దేవా ఇహ మాదయంతాం. గుహ్యాయ నమః. అభోదగ్నిః సమిధా జనానాం ప్రతిదేనుమివాయతీముషాసం. యహ్వా ఇవ ప్రవయాముజ్జిహానా ప్రవానవస్య సతేనాకమచ్చాం. నాభ్యై నమః. అగ్నిర్మూర్ధాదివః కకుత్పతి పృథివ్యా అయం. అపాగుం రేతాగుం సజిన్వతీం హృదయాయ నమః. మూర్ధానందివో అరతిం పృథివ్యా వై ఈశ్వానరమృతాయ జాతమగ్నిం. కవిగుం సమ్రాజమదితిం జనానామాసన్నాపాత్వం జనయంత దేవాః. కంఠాయ నమః. మర్మాణి తే వర్మభిశ్చాదయామి సోమస్త్వా రాజామృతేనాభివస్తాం. ఉరోర్వరీయో వరివస్తే అస్తు జయంతం త్వామనుమదంతు దేవాః. ముఖాయ నమః. జాతవేద యది వా పావకోశీం. వైశ్వానరో యది వా వైద్యుతోషీం. సంప్రజాభ్యో యజమానాయ లోకం. ఓర్జం పుష్టిం దదదభ్యావుస్వాం శిరసే నమః. ఓం బ్రహ్మ ఆత్మన్ వద సృజతాం తదకామయతాం సమాత్మనాపద్యేతి. ఆత్మన్నాత్మన్యిత్యామంత్రయతాం తస్మై దశమగుం హూత ప్రత్యశృణోతు.
स दशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतो त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान्नु हैनागश्चतुर्हूतार इत्याचक्षते तस्मा शुश्रूषपुत्रा नागुं हृदयतमः नेदिष्टो हृद्यतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद आत्मने नमः। ॐ येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहूता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ते यः संयतमनुतयं संयन्ति प्रायणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विददेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु सुषारदिरस्वानि वयन्मनुष्यान्ने नीयते भीसुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जिविष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् वृषः सामयजोगं स यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतै यत्परं च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनस्सिव सङ्कल्पमस्तु अचिन्त्यञ्च प्रमेयञ्च व्यक्ताव्यक्तपरञ्च यतो सूक्ष्मतरं ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु एकाच दशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च न्यद्भुतं च तन्मे मनस्सिव सङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निचित्तेष्टकाष्टगुं शरीरं तन्मे मनस्सिव सङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनस्सिव सङ्कल्पमस्तु यस्त्यैतं धीरा आपुनन्ति कवयो ब्रह्माणमेतं त्वा विवृणुतमिन्दुं
स्थावरं जङ्गमं यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीचस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतप्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतप्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोविर्युष्टन्दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवुत विस्पतस्पात् सम्बाहुभ्यान्नमति सम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानदीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितो बधिर्हविष्मन्तो नमसा विदेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुत मानो अर्भकं मानवुक्षन्तमुत मानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्रं रीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे वोचेमचन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवहां सबुध्निजा उपमा अस्य विष्टाः सतश्च योनिमशतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशय्यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विदेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीघुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु नमकं शमकं चैव पुरुषोक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनः शिवसङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्तस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽद्भवदैत्पुरुषः पादोऽस्येहाभवात् पुनः
ततो विश्वङ्ग्यक्रामतो सासनानसने अभीं तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषां देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्मयध्नस्य रद्धविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः वृषः सामानि जज्ञिरे चन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके क्षोभया ततः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताव्यकल्पयन् मुखं खिमस्य कौ बाहु कावोरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्यागुं शूद्रो अजायतां चन्द्रमा मनसो जातः चक्षो सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता प्रस्ताध्यमुदा जहारां चक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमैषन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषशोक्तगुं शिरसे स्वाहा ॐ अभ्यः सम्भूतपृथिव्यैरसाच्चां विश्वकर्मणः समवर्तताधिं तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्विनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणगुं शिखायै वषट् ॐ आशुस्यशानो वृषभो न युध्नो घनाघनः क्षोभनसर्षणीनां सङ्क्रन्दनो निमिषयेकवीरस्य तगुं सेना अजयः साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जुष्टुना युत्कारेण दुश्यवनेन दुष्णुना तदिन्द्रेण जयतसः सह द्वैयुधो नरहिषुहस्तेन वृष्णां सहिषुहस्तैः सनिसङ्गिभिर्वसे सग्स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टसि सोमपा बाहुषद्योर्ध्वधन्वा प्रतिहिताभिरस्तां बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपबाधमानः प्रपञ्चन् सेना आप्रमृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसाम् इमगुं स जाता अणुवीरयद्वमिन्द्रगुं सखायोऽनुसगुं रबद्धं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सहमानवुग्रहां
अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रतमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुःस्यवनप्रतनाषाढयुध्योऽस्माकगुंसेन अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञपुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानामरुतागुंस्यद्दवुग्रं महामनसां भुवनच्यवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्दः समृतेषु द्वसे स्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेव अवताहवेषु उद्दर्शयमगवन्नायुधान्युः सत्त्वनां मामकानां महागुंसे उद्वृत्रहन् वाजिनान् युद्रदानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दृश्या यदा सदा अवसृष्टा परापदशरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणा सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र पुत्रः विश्वः शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्तं यदप्रतिरदं द्वितीयो होतान्वाह आप्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो अनभिजितमेवाभिजयति दशम्भवति दश अक्षरां विराट् विराज्येमौ लोकौ विदृतावनयोर्लोकयोर्विदृत्य अदो दश अक्षरा विराडन्नं विराट् विराज्येवा नाध्येयम् प्रतिष्ठत्यस दिवव अन्तरिक्षमन्तरिक्षमिवाग्निईध्रमाग्निईध्रे ॐ नमो भगवते रुद्राय आशुस्सिशानो अप्रधिरथं कवचायहम् ॐ प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्मासि शर्म यजमानस शर्म मे यच्चैक एव रुद्रो न द्वितीयाय तस्त आकुस्ते रुद्रपशस्तञ्जुषस्त्वेषते रुद्रभागसहस्रस्राम्भिकया तञ्जुजस्वभेषजङ्गवेश्वाय पुरुषाय भेषमदो अस्मभ्यं भेषजगुंसि भेषजयदासते सुखं मेषाय मेष्य अवा आम्बरुद्रमदिमह्यवदेवं त्रयम्बकं यदानश्रेयसक्करद्यदानो वश्यसक्करद्यदानः पशुमतक्करद्यदानो व्यवसाययात् त्रयम्बकयजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् एष ते रुद्रभागस्तनुजस्वतेनावसेन परो मूजवतो तिह्यवत तदन्वापिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपते जाता एव प्रजा रुद्रान् निर्वधयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान् निर्वधयते एककपाला भवन्ति एकधैव रुद्रं निर्वधयते नाभिघारयति यदभिघारयेतु अन्तरवचारुणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य बाहदेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिको स्वायामेव दिशि रुद्रं निर्वधयते रुद्रो वा अपसुकाय आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेध्यं दृश्यात् यमेव द्वेष्ठीं तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरुति ब्रूयात् न ग्राम्यान् पशून् हिनस्तीं नारण्यान् चतुष्पदे जुहूति एष वा अग्नीनां षड्भीषो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वधयते एष ते रुद्रभागः सहस्रस्राम्भिकयेत्याह शरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्तीं यगुं हिनस्तीं तयैवैनगुं सह शमयति भेषजङ्गव इत्याह यावन्त एव ग्राम्या पशवः तेभ्यो भेषजं करोति
अव आम्बरुद्रमदिमहीत्याः आशिषमेवैतामास आस्ते त्रयम्बकैजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ते भगस्य लीप्सन्ते मूते कृत्वा सजन्ते यदा जनय्यते वसङ्करोति तादृगे वदतु एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते एस्माल्लोकाच्यवन्ते ये त्रयम्बकैश्चरन्ति आदित्यञ्चुरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति बिभ्राड्बृहत् पिबतु सोम्यं मद्वायुर्ददद्यज्ञपताविहृतं वातजूतो यो अभिरक्षतित्मन आप्रजा पुपोष पुरुदाभिराजति ॐ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् ॐ त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धोपमारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयस्त्वं पूषा विदतः पासिनुत्मनाम् आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होतानि ससादाय जीयानुवस्ते मातुः सुरबाहुलोके युवा कविपुरनिष्ठरुता वा धत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुरागा सुरभिर्वसानो भद्रामकर्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरदद्वीरुदः समञ्जन्नं सद्यो जज्ञानो विहीमिद्दो अख्यदारोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनेकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि तद्रे पावके तुभ्यन्त अङ्गिरस्तम विश्वा सुक्षितय पृतको अग्ने कामाय ये मिरे अस्यामतङ्कमग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम् अस्यामवाजमविवाजयन्त्योऽस्यामद्युम्नमजराजरन्ते श्रेष्ठैर्यविष्टभारताग्नेऽद्युमन्तमाभराम् वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नदद्भिर्यविष्टः यः पावकः पुरुतमः पुरोनिपृतोऽन्यग्निरनुयाति बर्वन्नम् आयुष्टे विश्वतो दददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्द अग्ने हविषोषुचानो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षिताधिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्टितिं देवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सृमण अजस्रमिन्दानयेनञ्जरते स्वाधीः शुचिपावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रिये रुचानः अग्निरमृतो अभवद्वयोभिर्यदेनन्ध्यौरयनयः सुरेताः आयदिसे नृपत्यन्ते च आनुःशुचिरेतो निषक्तं द्यौरभीके अग्निः सर्दमणवद्ययुवानग्स्वादयञ्जनयः सोदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्ने रायोरतमस्य प्रभूतौ भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमामृद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतो तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुंसि सत्यो अद्भुतो दाता वाजस्य गोमतः वुक्षान्नाय वस्यान्नायं सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सूनो अस्यद्मसद्वाशक्रे अग्निर्जनुषाज्यमान्नं सत्वन्नवोर्जसनवोर्जन्धाराजेवजेरवृक्षेक्षेष्यन्तः अग्न आयोगं शिपवस आशुवोर्जमिसञ्चनः
आरेभादस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोहिषा मन्द्रया देवजिह्वयाम् आदेवान् वक्षि यक्षिषाम् सनपावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्रा भ्राजन्त ये रते तव ज्योतिगुष्यच्चयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतपाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्दा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशाश्चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसास्त्रयो विगुंसेषु श्रयध्वं त्रयो विगुंसाश्चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयध्वं द्वात्रिगुंसास्त्रयस्त्रिगुंसेषु श्रयध्वं देवा आस्त्रिरेकादशस्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवत्मानवुत्तरसत्त्वानः यत्काम इदं जुहोमि तन्मे समृद्ध्यतां वयज्ञस्यामपतयोरयीनाम् ॐ भूर्भुवस्वः स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने सतरुद्रेयम् इति अस्त्राय पटो भूर्भुवः सुवरोमिति दिग्बन्धः ॐ हगुंसः सुशिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिर्धुरो न सतो नु सद्वरसदृशसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्टाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि विगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम वरसा नमः ॐ यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम शिरसा नमः ॐ ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुध्निया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवहां दृष्ट्या नमः ॐ महीध्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां पिपृता नो बरीमभिः मनसा नमः
ॐ उपस्वास्य पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्धवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम भुक्तिं विधेमां पद्भ्या नमः ॐ याते अग्ने रुद्रया तनोस्तयानः पाहि तस्या आस्ते स्वाहा याते अग्नेयासया रजासया हरासया तनोर्वरिशिष्टागह्वरेष्टोऽग्रं वचो अपावधीं त्वेषं वचो अपावधीगुं स्वाहा कराभ्य नमः ॐ यमै यमप्रस्तरमाहि सेदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्र आकविशस्तावहं त्वेना राजन् हविषा मादयस्वां कर्णाभ्य नमः ॐ वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते ॐ